एकोनपञ्चाशः सर्गः रावणप्रभावदर्शनम्। ततः स कर्मणा तस्य विस्मितो भीमविक्रमः हनुमान् रोषताम् राक्षो रक्षोऽधिपमवैक्षत भ्राजमानम् महार्हेण काञ्चनेन विराजत मुक्ताजालावृतेनाथ मकुटेन महाद्युतिम् वज्रसंयोगसंयुक्तैः महार्हमणिविग्रहैः हैमैराभरणैश्चित्रैः मनसेव प्रकल्पितैः महार्हक्षौमसंवीतम् रक्तचन्दनरूषितम् स्वनुलिप्तम् विचित्राभिः विविधाभिश्च भक्तिभिः विवृतैर्दर्शनीयैश्च रक्ताक्षैर्भीमदर्शनैः दीप्ततीक्ष्णमहादंष्ट्रैः प्रलम्बदशनच्छदैः शिरोभिर्दशभिर्वीरम् भ्राजमानम् महोजसम् नानाव्यालसमाकीर्णैः शिखरैरिव मन्दरम् नीलाञ्जनचयप्रख्यम् हारेणोरसिराजता पूर्णचन्द्राभवक्त्रेण सबलाकम् इवाम्बुदम् बाहुभिर्बद्धकेयूरैः चन्दनोत्तमरूषितैः भ्राजमानाङ्गदैः पीनैः पञ्चशीर्षैरिवोरगैः महति स्फाटिके चित्रे रत्नसंयोगसंस्कृते उत्तमास्तरणास्तीर्णे सूपविष्टम् वरासने अलङ्कृताभिरत्यर्थम् प्रमदाभिः समन्ततः बालव्यजनहस्ताभिः आरात् समुपसेवितम् दुर्धरेण प्रहस्तेन महापार्श्वेन रक्षसा मन्त्रिभिर्मन्त्रतत्त्वज्ञैः नुकुम्भेन च मन्त्रिणा उपोपविष्टम् रक्षोभिः चतुर्भिर्बलदर्पितैः कृत्स्नम् परिवृतम् लोकम् चतुर्भिरिव सागरैः मन्त्रिभिर्मन्त्रतत्त्वज्ञैः अन्यैश्च शुभबुद्धिभिः अन्वास्यमानम् सचिवैः सुरैरिव सुरेश्वरम् अपश्यद् राक्षसपतिम् हनुमान् अतितेजसम् विष्टितम् मेरुशिखरे सतोऽयमिव तोयदम् सतैः सम्पीड्यमानोऽपि रक्षोभिर्भीमविक्रमैः विस्मयम् परमम् गत्वा रक्षोऽधिपमवैक्षत भ्राजमानम् ततो दृष्ट्वा हनुमान् राक्षसेश्वरम् मनसा चिन्तयामास तेजसा तस्य मोहितः अहो रूपमहो धैर्यम् अहो सत्त्वमहो द्युतिः अहो राक्षलक्षणयुक्तता यद्य धर्मो न बलवान् स्यादयम् राक्षसेश्वरः स्यादयम् सुरलोकस्य शशक्रस्यापि रक्षिता अस्य क्रूरैर्नृशंसैश्च कर्मभिर्लोककुत्सितैः तेन बिभ्यति खल्वस्मात् लोकाः सामरदानवाः अयम् ह्युत्सहते क्रुद्धः कर्तुमेकार्णवम् जगति इति चिन्ताम् बहुविधाम् अकरोन्मतिमान् कपिः दृष्ट्वा राक्षसराजस्य प्रभावममितौजसः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे रावणप्रभावदर्शनम् नाम 49 सर्गः।